मम प्रियाः देशवासिनः नमस्कारः। दिवसद्वय पूर्वस्य कानिचन अद्भुतानि छायाचित्राणि कानिचन स्मरणीयानि पलानि च साम्प्रतमपि मदीय नयनयोः समक्षं वर्तन्ते। अतः अस्मिन् क्रमे मन की बात इत्यस्य आरम्भं तैरेव पलैः कुर्मः। टोक्यो ओलम्पिक्स् क्रीडा महोत्सवे त्रिवार्णिकं ध्वजमादाय प्रचलतः भारतीय क्रीडकान् दृष्ट्वा न केवलम् अहम् अशेषदेशः रोमाञ्चितः सञ्जातः, सम्पूर्णोऽपि देशः यथा एकीभूय स्वीयान् इमान् योद्धॄन् अकथयत् विजयी भव विजयी भव। यदा एते क्रीडकाः भारतात् प्रस्थिताः तदा एतैः साकं संलापस्य, तेषां विषये अभिज्ञानस्य, देशं च तद्ज्ञापनस्य अवसरं प्राप्तवान्। एते क्रीडकाः जीवनस्य अनेकानि समाह्वानानि अतिक्रामन्तः अत्र सम्प्राप्ताः सन्ति। अद्य तेषां पार्श्वे भवतां प्रेम्णः समर्थनस्य च शक्तिः अस्ति। अतः आगच्छन्तु, सम्भूय सर्वेषामपि स्वीयक्रीडकानां कृते निज शुभकामनाः वदाम, तेषां च उत्साहं वर्धयाम। सामाजिक माध्यमेषु ओलम्पिक्स् क्रीडकानां समर्थनार्थम् अस्मदीयं विक्टरी पंच कैम्पेन इति विजय प्रहाराभियानं सम्प्रति आरभत। भवन्तोऽपि स्वीय क्रीडकवृन्देन साकं स्वीयं विजय प्रहारं संविभाजयन्तु, भारतस्य कृते च विजयध्वनिं प्रसारयन्तु। सखायः, देशस्य कृते योऽपि त्रिवर्णम् उत्थापयति तस्य सम्माने भावस्पन्दनम् अनिवार्यत्वेन भवति। देशभक्तेः इयं भावना अस्मान् योजयति। श्वो अर्थात् जुलाई मासस्य 26 दिने करगिल विजय दिवसः अपि आपतति। करगिल संघर्षः भारतीय सेनानां शौर्य संयमस्य प्रतीकः, यो हि अखिल संसारेण अवलोकितः। एतद्वारम् एषः गौरवास्पदः दिवसोऽपि अमृत महोत्सव मध्ये मानयिष्यते इति कृत्वा एषः विशेषतरः सञ्जातः। अहम् अपेक्षे यद् भवन्तः करगिल संघर्षस्य रोमाञ्चकरीं गाथाम् अवश्यमेव पठन्तु। वयं सर्वे च करगिल योद्धृभ्यः नमाम। सखायः, ऑगस्ट मासे 15 दिने देशः स्वीय स्वतन्त्रतायाः 75तमं वर्षं प्रविशति। एतदस्माकं सौभाग्यं यत् स्वाधीनतायाः अस्य अवसरस्य कृते देशेन आशताब्दं प्रतीक्षितम्। वयं तस्याः 75 वर्षपूर्तेः साक्षिणः भवामः। भवद्भिः स्मृतं भवेत् यत् स्वतन्त्रतायाः 75 वर्षपूर्तिं मानितुं मार्च मासे 12 दिने बापू महोदयस्य साबरमती आश्रमतः अमृत महोत्सवस्य आरम्भः सञ्जातः। अस्मिन्नेव दिने पूज्य बापू चरणस्य दाण्डी यात्रापि पुनरुज्जीविता। तावदारभ्य जम्मू कश्मीरतः पुदुच्चेरीं यावत् गुर्जरदेशतश्च पूर्वोत्तरं यावत् अमृत महोत्सव सम्बद्धाः कार्यक्रमाः आयोज्यन्ते। एतादृशाः अज्ञातप्राय घटनाः स्वाधीनता योद्धारश्च आवर्तन्त, येषां योगदानं तु महनीयम् अवर्तत, परं तेषां चर्चा नगण्यप्राया एव अवर्तत। तेषां विषयेऽपि जनाः ज्ञातवन्तः सन्ति। मोइरांग डे इत्यस्य उदाहरणं विचारयन्तु। मणिपुरस्य लघुजनपदः मोइरांगः कदाचित् नेताजी सुभाष चंद्र बोस महाभागस्य इंडियन नेशनल आर्मी INA इत्यस्य प्रमुखकेन्द्रमासीत्। स्वातन्त्र्यपूर्वम् अत्र INA सेनानां कर्नल शौकत मलिकेन ध्वजारोहणं कृतमासीत्। अमृत महोत्सवान्तर्गतम् एप्रिल मासस्य 14 दिने पुनरेकवारं मोइरांग जनपदे ध्वजारोहणं सम्पादितम्। अन्येऽपि स्वाधीनता सैनिकाः महापुरुषाश्च सन्ति, ये अमृत महोत्सवे देशेन स्मर्यन्ते। सर्वकारस्य सामाजिक संघटनानां च पक्षतः एतत् सम्बद्धाः कार्यक्रमाः सततम् आयोज्यन्ते। एतादृशम् एव आयोजनम् ऑगस्ट मासे 15 दिने आयोजयिष्यते। एषः प्रयासः राष्ट्रगान सम्बद्धः अस्ति। सांस्कृतिक मंत्रालयस्य प्रयासः अस्ति यत् अस्मिन् दिने अधिकाधिकाः भारतवासिनः मिलित्वा राष्ट्रगानं गायन्तु। अस्य कृते एकं जालस्थानमपि विरचितमस्ति, राष्ट्रगान.in इति। एतेन अभियानेन संयुक्ताः भवितुं शक्नुवन्ति। अहम् अपेक्षे यत् भवन्तः अस्मिन् अद्भुतोपक्रमे सहभागिनः भविष्यन्ति। एतादृशानि अनेकानि अभियानानि प्रयासाश्च भवन्तः अनागते काले सम्मुखीकरिष्यन्ति। अमृत महोत्सवः सर्वकारस्य कार्यक्रमः नास्ति, नैव च कस्यचित् राजनीतिक दलस्य अभियानमस्ति।
एषः कोटि कोटि भारतवासिनां कार्यक्रमः। प्रत्येकं स्वतन्त्रः कृतज्ञश्च भारतीयः स्वीय स्वातन्त्र्य योद्धॄन् प्रति नमितोऽस्ति। अस्य महोत्सवस्य मूलभावस्तु अतिविस्तीर्णः, यस्य अन्तर्गतं स्वाधीनता सैनिकानां मार्गानुसरणं, तेषां स्वप्नानुसारेण देशनिर्माणं चापि करणीयम्। यथा स्वाधीनतामत्ताः स्वतन्त्रतायै एकीभूताः आसन्, तथैव अस्माभिरपि देशविकासाय संघटितैः भाव्यम्। अस्माभिः देशस्य कृते जीवितव्यं, कार्यं च करणीयम्। अस्मिन् लघुप्रयासाः अपि महत् परिणामान् आपादयन्ति। दैनन्दिन कार्य सम्पादनेऽपि वयं राष्ट्रनिर्माणं कर्तुं पारयामः। यथा वोकल फॉर लोकल इति स्थानीय वस्तूनां प्रयोगाभियानम्। स्वदेशीयानां स्थानीयोद्यमीनां कलाकाराणां शिल्पिनां तन्तुवायानां च समर्थनम् अस्माकं स्वभावत्वेन भवितव्यम्। ऑगस्ट मासे 7 दिने आपद्यमानः नेशनल हैंडलूम डे इति राष्ट्रिय हस्तवेम दिवसः एतादृगवसरः भविता, यदा वयं सप्रयासमपि एतत् कर्तुं शक्षामः। राष्ट्रिय हस्तवेम दिवसेन साकम् ऐतिहासिक पृष्ठभूमिः आबद्धा अस्ति। अस्मिन्नेव दिने 75 वर्षे स्वदेश्यान्दोलनम् आरब्धमासीत्। सखायः अस्माकं देशस्य ग्रामीणेषु अपि च आदिवासी क्षेत्रेषु हस्तवेमोद्योगः धनार्जनस्य प्रमुख स्रोतः वर्तते। अस्मिन् क्षेत्रे लक्षाधिकाः महिलाः तन्तुवायाः शिल्पिनश्च संयुक्ताः। भवतां लघुप्रयासाः तन्तुवायेषु नूतनम् आश्वासनम् उद्भावयिष्यन्ति। भवन्तः स्वयं किमपि क्रीणन्तु, स्वीयानुभवान् च अन्यान् कथयन्तु। भ्रातरः, वयं यदा स्वतन्त्रतायाः 75 वर्षपूर्तिम् आयोजयामः तदा एतावत् दायित्वं तु अस्माभिः सोढव्यं भवति। भवद्भिः दृष्टं भवेत् यत् 14-2000 वर्षात् आरभ्य मन की बात माध्यमेन वयं प्रायः खादी विषये चर्चां कुर्मः। एषः भवतामेव प्रयासः यत् साम्प्रतं देशे खादी वस्त्राणां विक्रयः नैकधा अभिवर्धितोऽस्ति। अपि च कोऽपि चिन्तितुम् अर्हति यत् खादी वस्त्राणां कस्मिंश्चित् भण्डारे एकस्मिन् दिने 1 कोट्यधिक रूप्यकाणां विक्रयः भवितुम् अर्हति। परं भवद्भिः एतदपि प्रदर्शितमस्ति। भवन्तः यदापि खादी निर्मितं किमपि क्रीणन्ति तदा एतस्य लाभः निर्धनतन्तुवायानां भगिनी भ्रातॄणां च कृते एव भवति। अतः खादी क्रयः अपि एकदृशा जनसेवा, देशसेवा चास्ति। ममाग्रहः यत् भवन्तः सर्वे मम प्रियाः भगिनी भ्रातरः ग्रामीणेषु क्षेत्रेषु निर्मितान् खादी उत्पादान् अवश्यं क्रीणन्तु। तच्च #myhandloom_mypride इत्यत्र संविभाजयन्तु। सखायः, चर्चा यदा स्वातन्त्र्यान्दोलनस्य खादी इत्यस्य वा भवति तदा पूज्य बापू महोदयस्य स्मरणं स्वाभाविकमेव। यथा बापूचरणस्य नेतृत्वे भारतं त्यज इत्यान्दोलनं सञ्चालितमासीत्, तथा एव अद्य प्रत्येकं देशवासिना भारत जोडो अर्थात् भारतं संयोजय इत्यभियानस्य नेतृत्वं वोढव्यमस्ति। अस्माकं कर्तव्यमिदं यद् वयं स्वीयदायित्वोद्वहनम् एवं करवाम येन अस्माकं वैविध्यपूरितस्य भारतस्य ऐक्यं सुकरं भवेत्। तर्हि आगच्छन्तु अमृत महोत्सवे वयम् अमृत संकल्पं धारयाम यद् देशः एव अस्माकं सर्वोत्तमा आस्था, अन्यतमा च प्राथमिकता स्थास्यति। नेशन फर्स्ट ऑलवेज फर्स्ट अर्थात राष्ट्रं प्रथमं सदैव प्रथमम् इति मन्त्रेण अस्माभिः अग्रे सरणीयम्। मम प्रियाः देशवासिनः, अद्याहं मन की बात शृण्वद्भ्यः युवमित्रेभ्यः विशेषाभारं प्रकाशयितुम् इच्छामि। कतिपयदिनपूर्वमेव माइगोव पक्षतः मन की बात इत्यस्य श्रोतॄणां विषये एकम् अध्ययनं सम्पादितम्। अस्मिन् शोधे अधीतं यत् मन की बात प्रसारणाय संदेश परामर्श प्रेषकेषु प्रमुखतः के सन्ति इति। अध्ययनानन्तरं परिणामोऽयम् अवाप्तः यत् संदेश परामर्श प्रेषकेषु प्रतिशतं 75 मिताः जनाः 35 वर्षतः न्यूनवयस्काः भवन्ति। अर्थात् भारतस्य यविष्ठाः मन की बात इत्येतं निर्देशयन्ति। अहमिदं शुभसङ्केतत्वेन अवलोकयामि। मन की बात एतादृशं माध्यमं वर्तते यत्र नियतभावः संवेदना च स्तः। मन की बात इत्यस्मिन् वयं सोत्साहं चर्चां कुर्मः। अस्य चारित्र्यं समष्टिकरं वर्तते।
नियतात्मकानां विचाराणां मंत्रणानां च कृते भारतस्य युवजनानां सक्रियता माम् आनन्दयति। अहं प्रसन्नोऽस्मि यत् मन की बात माध्यमेन मया युवजनानां मनोभावाभिज्ञानस्य अवसरश्चापि अवाप्यते। सखायः, भवद्भिः प्रेषिताः सन्देशाः एव मन की बात इत्यस्य वास्तविकं सत्त्वम् आवहन्ति। भवतां मंत्रणाः एव मन की बात माध्यमेन भारतस्य वैविध्यं प्रकाशयन्ति। भारतवासिनां सेवात्याग भावानां च सुगन्धं दिशासु प्रसारयन्ति। अस्माकं श्रमशीलानां यूनां नवोन्मेषाः सर्वान् उत्प्रेरयन्ति। मन की बात माध्यमेन भवन्तः अनेक दृशा विचारान् प्रेषयन्ति। तत्सर्वेषु चर्चा न सम्भाव्यते, परं तेषु बहून् विचारान् अहं सम्बद्ध विभागेभ्यः अवश्यं प्रेषयामि, येन तेषु विधेयं कर्तुं शक्यते। सखायः, भवद्भ्यो अहं साई प्रणीथस्य प्रयासानां विषये कथयितुम् इच्छामि। साई प्रणीथः एकः सॉफ्टवेयर अभियन्ता आन्ध्रप्रदेश वास्तव्यः अस्ति। विगतवर्षे तेन दृष्टं यत् तस्य प्रदेशे प्रतिकूल जलवायु कारणेन कृषकैः प्रभूतहानिः सम्मुखीकृता। जलवायु विज्ञाने तस्य रुचिः नैकवर्षेभ्यः अवर्तत। अनेन स्वीय रुचिं प्रतिभां च कृषकाणां कल्याणाय प्रयोक्तुं निर्णीतम्। साम्प्रतम् असौ विविध दत्त स्रोतोभिः जलवायु दत्तं क्रीणाति, तेषां विश्लेषणं करोति, स्थानीय भाषायां च नैकमाध्यमैः कृषकेभ्यः प्रेषयति। जलवायु स्थितिम् अतिरिच्य प्रणीथ महोदय विविधासु जलवायु स्थितिषु जनैः किं करणीयम् इति विषयेपि मार्गदर्शनं करोति। जलाप्लावनं, झञ्झावातं, तडित्पतनं चेत्यादि स्थितिषु प्राणरक्षणं कथं सम्पाद्यम् इत्यालक्ष्यापि असौ जनैः सम्भाषते। सखायः, एकतस्तु एतस्य यू सॉफ्टवेयर अभियन्त्रिणः प्रयासाः हृदयस्पर्शिणः सन्ति। अपरतः अस्माकम् एकेन मित्रेण क्रियमाणः प्रविध्युपयोगः अपि भवतः आश्चर्यान्वितान् करिष्यति। एतन्मित्रम् ओडिशाया सम्बलपुरस्य ग्रामवासी इसाक मुंडा महाभागः अस्ति। इसाकः कदाचित् दैनिक श्रमिकरूपेण कार्यं करोति स्म, परमधुनासौ अन्तर्जाल महारथी सञ्जातः। स्वीय यूट्यूब प्रणाल्या पर्याप्त धनार्जनं करोति। स्वीय दृश्य श्रव्यांकनेषु असौ स्थानीय भोज्यानां पारंपरिक भोजन निर्माण विधीनां स्वीय ग्रामस्य आत्मनः जीवनशैल्याः परिवारस्य अन्नपानाभ्यासानां च दर्शनं प्रामुख्येन कारयति। यूट्यूबर रूपेण तस्य यात्रा 2020 वर्षस्य मार्च मासे आरब्धा। तावद् एतेन ओडिशायाः प्रसिद्धस्य स्थानीय भोज्यस्य पखाल इत्यस्य दृश्य श्रव्यांकनं प्रस्तुतमासीत्। ततः परं तेन शताधिकानि दृश्य श्रव्यांकनानि आरोपितानि। एतेषाम् एषः प्रयासः नैककारणे विलक्षणः अस्ति। एतेन नगरवासिभिः तस्याः जीवनशैल्याः दर्शनावसरः लभ्यते, यस्याः विषये ते अधिकं न जानन्ति। इसाक मुंडा महाभागः संस्कृतिं भोज्यपानं च समत्वेन सेवते, अस्मान् चापि प्रेरयति। सखायः, यदि वयं प्रौद्योगिक्याः विषये चर्चयन्तः स्मः तर्हि अहम् एकम् इतोपि रुचिविषयं चर्चयितुम् इच्छामि। अनतिचिरम् एव भवद्भिः पठितं स्यात्, दृष्टं वा स्यात् यत् IIT मद्रास् इति संस्थानस्य पूर्वछात्रद्वारा स्थापितेन नवारब्ध समवायेन किञ्चन 3D मुद्रितगृहं निर्मितम् अस्ति। 3D मुद्रणेन गृहनिर्माणं कथमिदं संवृत्तं? वस्तुतः अनेन नवारब्ध समवायेन सर्वप्रथमं 3D मुद्रके 3 डायमेंशनल इति त्रिविम स्वरूपं विनिवेश्य विशेष प्रकारकेण सम्मिश्रणेन स्तरशः एकं त्रिविम स्वरूपं निर्मितम्। भवन्तः एतत् ज्ञात्वा प्रसन्नाः भविष्यन्ति यत् आराष्ट्रमेतादृशाः अनेके प्रयोगाः जायन्ते। कश्चन कालः आसीत् यदा लघुनिर्माणकार्ये अपि वर्षाणि व्ययितानि भवन्ति स्म, परम् अद्यत्वे प्रौद्योगिक्याः कारणेन भारतस्य स्थितिः परिवर्तमाना अस्ति। कतिपयकालपूर्वं वयं विश्वस्य एतादृशान् नवाचारयुतान् समवायान् आमन्त्रयितुं ग्लोबल हाउसिंग टेक्नोलॉजी चैलेंज इति प्रकल्पं लोकाय अर्पितवन्तः आस्म। अयं हि देशे एतदनुगुणं विरलः कश्चन प्रयासः अस्ति। अतः वयम् एतस्मै लाइट हाउस प्रोजेक्ट्स इति नाम उद्घोषितवन्तः। अधुना देशे 6 विभिन्नस्थानेषु विद्युत् स्तंभ प्रकल्पेषु तीव्रगत्या कार्यं प्रवर्तते।
विद्युत्स्तंभ प्रकल्पेषु नूतनायाः प्रौद्योगिक्याः नवाचारस्य च प्रयोगः विधीयते येन निर्मितिकालः न्यूनः भवति। सहैव यानि गृहाणि निर्मीयन्ते तानि इतोपि स्थिराणि उचितमूल्ययुतानि सौविध्यप्रदायकानि च भवन्ति। अनतिचिरमेव अहं ड्रोन्स इत्येतैः यन्त्रैः प्रकल्पान् समीक्षितवान्, कार्यप्रगतेः अवलोकनं च कृतवान्। इंदौर नगरस्य प्रकल्पे इष्टिकाया अथ च मोर्टार वॉल्स इत्यस्य स्थाने प्रीफैब्रिकेटेड सैंडविच पैनल सिस्टम इत्यस्य प्रयोगः क्रियते। राजकोटे विद्युत्स्तंभाः फ्रेंच प्रौद्योगिक्याः निर्मीयमाणाः सन्ति, येषु टनल माध्यमेन मोनोलिथिक कंक्रीट कंस्ट्रक्शन इत्यस्याः प्रौद्योगिक्याः प्रयोगः क्रियते। अनया प्रौद्योगिक्या निर्मित गृहाणि आपदः सम्मुखीकर्तुम् अपेक्षया क्षमाः भविष्यन्ति। चेन्नई नगरे अमेरिका फिनलैंड चेत्यनयोः प्रीकास्ट कंक्रीट सिस्टम इत्याख्यायाः प्रौद्योगिक्याः उपयोगः प्रवर्तते। अनेन भवनानि शीघ्रमपि निर्मितानि भवन्ति, व्ययः अपि न्यूनः भवति। रांची नगरे जर्मनी देशस्य 3D निर्मिति प्रणालीम् उपयुज्य गृहाणि निर्मास्यन्ते। एतदन्तर्गतं प्रत्येकं प्रकोष्ठः पृथक् निर्मितो भविष्यति। अनन्तरं पूर्ण संरचना तथैव योजयिष्यते यथा खण्डात्मकस्य क्रीडनकस्य योजनं क्रियते। अगरतलायां न्यूजीलैंड देशीयया प्रौद्योगिक्या अयस्क संरचनया गृहाणि निर्मीयन्ते, यानि बृहतः भूकम्पान् सम्मुखीकर्तुं समर्थानि स्युः। तत्रैव लखनऊ नगरे कैनेडा देशस्य प्रौद्योगिकी प्रयुज्यमाना अस्ति। एतस्यां प्लास्टर पेंट चेत्येतयोः आवश्यकता न भविष्यति। अथ च तीव्रगत्या गृहनिर्माणाय पूर्वनिर्मितानां भित्तीनाम् एव प्रयोगः भविष्यति। सखायः अद्यत्वे देशे अयं प्रयासः जायते यत् प्रोजेक्ट इन्क्युबेशन केन्द्रवत् कार्याचरणं कुर्मः। अनेन अस्माकं योजनाकर्तारः, वास्तुकाराः, अभियन्तारः, छात्राश्च नवीनां प्रौद्योगिकीं ज्ञास्यन्ति अथ प्रयोगार्थम् अपि समर्थाः भविष्यन्ति। एताः वार्ताः विशेषेण आत्मीयानां यूनां कृते कुर्वन् अस्मि, येन अस्मदीयाः युवानः राष्ट्रहितम् अवलम्ब्य प्रौद्योगिक्याः नूतनानि क्षेत्राणि प्रति प्रोत्साहिताः भवेयुः। मम प्रियाः देशवासिनः, आङ्ग्लभाषायाः इयं सूक्तिः भवद्भिः श्रुता स्यात्। टू लर्न इज टू ग्रो, अर्थात शिक्षणेन एव अग्रे वर्धनम् अस्ति। यदा वयं किमपि नूतनम् अवगच्छामः तदा प्रगतेः नूतनमार्गाः अस्मभ्यं स्वयमेव उद्घाटिताः भवन्ति। यदा कदापि प्रवर्तमानात् पृथक् किमपि नूतनं कर्तुं प्रयासः अभवत् तदा मानवतायै नवद्वाराणि सर्वदा उद्घाटितानि। नूतन युगस्य आरम्भः जातः। अथ च भवद्भिः दृष्टं स्यात् यदा कुत्रापि नूतनं किमपि भवति तस्य परिणामः प्रत्येकं जनं आश्चर्यान्वितं करोति। अधुना यदि अहं पृच्छेयं यत् कानि तानि राज्यानि यानि भवन्तः सेवफलेन सह योजयिष्यन्ति, तर्हि स्वाभाविकतया भवतां मनस्सु सर्वप्रथमं हिमाचल प्रदेशस्य, जम्मू काश्मीरस्य, उत्तराखण्डस्य च नामानि आयास्यन्ति। परं यदि वदेयं यत् अस्यां सूच्यां भवन्तः मणिपुरस्य अपि नाम योजयन्तु तर्हि सम्भवतः भवन्तः आश्चर्यचकिताः भविष्यन्ति। किमपि नूतनं करणीयम् इत्येवं मनसि निधाय मणिपुरस्थैः युवभिः अद्भुतमिदं कृतम्। अद्यत्वे मणिपुरस्य उखरुल जनपदे सेवफलस्य कृषि वर्धताम् एति। अत्रत्याः कृषकाः स्वीयोद्यानेषु सेवफलानि उत्पादयन्तः सन्ति। सेवफलानि उत्पादयितुम् एतैः जनैः हिमाचलं गत्वा यथाविधिः प्रशिक्षणमपि स्वीकृतम्। एतेषु एव एकः अस्ति TS रिंगफामियोंगः। वृत्त्या एषः विमानाभियन्ता अस्ति। तेन स्वपत्न्या श्रीमत्या TS एंजेल इत्यनया सह सेवफलोत्पादनम् आरब्धम्। एवं प्रकारेण अबुंगशी श्रीमरे ऑगस्टीना अपि स्वीये उद्याने सेवोत्पादनं कृतवती। अबुंगशी दिल्ली नगरे वृत्तिं कुर्वन्ती आसीत्। इतः परित्यज्य सा ग्रामं गत्वा सेव कृषिम् आरब्धवती। मणिपुरे अद्यत्वे एतादृशाः अनेके सेवफलोत्पादकाः सन्ति यैः किमपि नूतनं कृत्वा प्रदर्शितम्। सखायः अस्माकम् आदिवासी समुदाये बदरीफलानि लोकप्रियाणि जायन्ते। आदिवासी समुदायीयाः जनाः सर्वदा बदरीफलस्य कृषिं कुर्वन्ति। परं कोविड-19 महामार्याः अनन्तरम् अस्य कृषि विशेषरूपेण वर्धमाना अस्ति। एतादृशः एव त्रिपुरायाः उनाकोटी क्षेत्रस्य 32 वर्षदेशीयः मम युव सहयोगी अस्ति विक्रमजित् चकमा। सः बदरी कृषेः आरम्भं कृत्वा प्रभूतं लाभम् अर्जितवान् अथ अन्यान् अपि जनान् बदरीफलस्य कृषिं कर्तुं प्रेरयति।
राज्यशासनमपि एतादृशानां सहयोगाय अग्रे आगतम्। शासनेन एतदर्थम् अनेकाः विशिष्टाः उत्पादवाटिकाः निर्मिता, येन बदरी कृषिं कुर्वताम् अपेक्षा आवश्यकताः वा पूर्णाः भवेयुः। यदि कृषिकार्ये नवाचाराः भवन्ति तर्हि कृषेः उपोत्पादनेषुपि नवाचाराः अवालोक्यन्ते। सखायाः उत्तर प्रदेशस्य लखीमपुर खीरी क्षेत्रे विहित प्रयासस्य विषये अपि संज्ञातवान्। कोविड काले एव लखीमपुर खीरी क्षेत्रे नूतन पदक्षेपः आरब्धः। तत्र महिलाभ्यः कदलीपादपस्य अपशिष्टात् अधोभागतः फाइबर इति निर्मातुं प्रशिक्षण कार्यम् आरब्धम्। अवकरतः प्रयोगयोग्यं कर्तुं मार्गः। कदलीपादपस्य मूलभागं कर्तयित्वा यन्त्रसहायताया बनाना फाइबर इत्यस्य निर्माणं भवति, यद्धि जूट अथवा सन इति पदार्थवत् भवति। अनेन फाइबर इत्येतेन पदार्थेन हस्तस्यूतः, आसनं, कटः कियन्त्यपि वस्तूनि निर्मीयन्ते। अनेन एकं तु अवकरस्य प्रयोगः आरब्धः, अपरत्र च ग्रामवासिनीभ्यः अस्माकं मातृभ्यः भगिनीभ्यः एकम् इतोपि आयसाधनं प्राप्तम्। बनाना फाइबर इत्यस्य कार्येण एकस्याः स्थानीय महिलायाः प्रतिदिनं 400 रूप्यकतः 600 परिमितः आयः भवति। लखीमपुर खीरी क्षेत्रे 100 एकड़ परिमिते क्षेत्रे कदली कृषिः भवति। कदली फलोत्पत्तेः अनन्तरं प्रायशः कृषकाः अवशिष्ट कदलीपादपानाम् अधोभागान् अन्यत्र क्षेप्तुमपि धनव्ययं कुर्वन्ति। तेषाम् एतद् धनमपि अधुना रक्षितं भवति। अर्थात् आम्राणां बीजमूल्येन आस्वादनम् इत्युक्ते कार्यमपि भवति, व्ययः अपि अधिकः न भवति इति एतत् कथनमत्र अन्वेति। सखायाः एकतः बनाना फाइबर इत्यनेन उत्पादाः निर्मीयन्ते, अपरतः कदलीचूर्णेन डोसा, गुलाब जामुन सदृशानि स्वादिष्ट व्यञ्जनानि अपि निर्मीयन्ते। कर्णाटकस्य उत्तर कन्नड, दक्षिण कन्नड चेत्यनयोः जनपदयोः महिलाः एतद् अद्भुतं कार्यं कुर्वत्यः सन्ति। एतस्य अपि आरम्भः कोरोना काले अभवत्। एताभिः महिलाभिः न केवलं कदलीचूर्णेन डोसा, गुलाब जामुन सदृशानि व्यञ्जनानि निर्मितानि, अपि तु एतेषां चित्राणि अपि सामाजिकमाध्यमेषु प्रसारितानि। यदा अधिकाः जनाः कदलीचूर्ण विषये ज्ञातवन्तः तदा कदलीचूर्णाय अनुरोधः अपि वृद्धः, येन च महिलानाम् आयः अपि वृद्धिङ्गतः। लखीमपुर खीरी क्षेत्रवत् अत्रापि एनं नवाचारयुतं प्रकल्पं महिलाः एव अग्रे नयन्त्यः सन्ति। सखायाः एतादृशानि उदाहरणानि जीवने किमपि नूतनं कर्तुं प्रेरणाभूतानि जायन्ते। भवतः परितः अपि एतादृशा अनेके जनाः स्युः। यदा भवतः परिवारः मनोगतान् प्रकाशयन् स्यात् तदा एतान् विषयान् अपि चर्चाया अंशत्वेन स्वीकुर्वन्तु। कदापि समयं निष्कास्य बालैः सह एतादृश प्रयासान् द्रष्टुम् आगच्छन्तु। अवसरे च लब्धे सति स्वयम् अपि एतादृशं कृत्वा प्रदर्शयन्तु। इतोपि एतत् सर्वं यदि भवन्तः मया सह नमो ऐप् अथवा माई गोव् इत्यत्र लेखिष्यन्ति तर्हि मम आनन्दः भवेत्। मम प्रियाः देशवासिनः, अस्माकं संस्कृतग्रन्थेषु एकः श्लोकः विद्यते, आत्मार्थं जीवलोकेऽस्मिन् को न जीवति मानवः, परम परोपकारार्थम यो जीवति स जीवति। अर्थात आत्मनः कृते तु संसारे प्रत्येकमपि जीवति, परम वास्तविक रूपेण सा एव व्यक्तिः जीवति या परोपकाराय जीवति। भारत मातुः पुत्र पुत्रीणां परोपकारिक प्रयासानां वार्ता एतदेव तु अस्ति मन की बात इति कार्यक्रमे। अद्यापि एतादृशानाम् एव इतोपि कतिपय सहयोगिनां विषये वयं वार्तां कुर्मः। एकः सहयोगी अस्ति चण्डीगढ़ नगरतः। चण्डीगढ़ नगरे अहम् अपि कतिपय वर्षाणि यावत् अवसम्। एतत् नगरम् अत्यन्तं प्रसन्नतायुतं सुन्दरं चास्ति। अत्रत्यवासिनः अपि हृदय सम्राजाः सन्ति। पुनश्च यदि भवान् भोजनप्रियः तर्हि भवान् इतोपि आनन्दितः भविष्यति। अस्यैव चण्डीगढ़ नगरस्य 29 सेक्टर क्षेत्रे संजय राणा वर्यः फूड स्टॉल इति खाद्यापणं चालयति। तत्रैव द्विचक्रिकायां छोले भटूरे इत्याख्यं खाद्यं विक्रीणाति। एकदा तस्य पुत्री रिद्धिमा, भागिनी रिया च एकं विचारं स्वीकृत्य तस्य पुरतः उपस्थिते। उभाभ्याम् असौ महोदयः निवेदितः यत् ये खलु कोविड सूच्यौषधस्य सेवनं करिष्यन्ति तेभ्यः निःशुल्कं छोले भटूरे इति खाद्यं भोजयेत्। एतदर्थं सः अपि सानन्दं तत्परः अभवत्। तेन शीघ्रमेव एषः उत्तमः विचारः प्रयासः च आरब्धः। संजय राणा महोदयस्य आपणे निःशुल्कं छोले भटूरे इति खादनाय समानदिनस्य सूच्यौषध सेवनस्य प्रमाणं दर्शनीयम्।
सूच्यौषध सेवन संदेशः दर्शिते सति सः भवतः स्वादिष्टं छोले भटूरे खाद्यं प्रदास्यति। कथ्यते यत् समाजस्य सहयोगाय धनापेक्षया सेवाभावानां कर्तव्यभावानां चाधिका आवश्यकता भवति। अस्मदीयः भ्राता संजयः कथनम् एतत् सार्थकीकर्तुम् अस्ति। सखायः एतादृशस्य एव कर्मणः चर्चाम् अद्य कर्तुम् इच्छामि। एतत् कार्यं भवति तमिलनाडु राज्यस्य नीलगिरि क्षेत्रे। तत्र राधिका शास्त्री वर्या एम्बुरेक्स इति प्रकल्पस्य आरम्भं कृतवती। अस्य प्रकल्पस्य लक्ष्यम् अस्ति पर्वतीय क्षेत्रेषु रोगिभ्यः चिकित्सा सौविध्याय सरलतया यातायात व्यवस्था प्रदानम्। राधिका कुन्नूर क्षेत्रे एकं कैफे इति अल्पाहार गृहं चालयति। तया स्वीय कैफे सहयोगिभिः एम्बुरेक्स सेवायै अर्थः एकत्रीकृतः। नीलगिरि पर्वतेषु अद्य 6 एम्बुरेक्स सेवारतानि सन्ति। दूरे निवसताम् आपत्समये रोगिणाम् उपयोगाय प्रयुज्यन्ते। एम्बुरेक्स इत्यस्मिन् रोगिशय्या, प्राणवायु वातिभाण्डं, प्राथमिक औषधयः, अन्यवस्तूनि च उपलब्धानि सन्ति। सहयोगिनः संजयवर्यः भवतु राधिका महोदया वा एतेषाम् उदाहरणे ज्ञायते यत् वयं स्वकार्यं स्वकीयं व्यवसायं वृत्तिं वा कुर्वाणाः वा सेवाकार्याणि कर्तुं शक्नुमः। सखायः कतिपय दिनानि पूर्वम् अत्यन्तं रुचिकरः भावात्मकः च कार्यक्रमः जातः येन भारत जॉर्जिया देशयोः मैत्री दृढतां प्राप्नोत्। अस्मिन् समारोहे भारतेन सेंट क्वीन केटेवान इत्यस्याः होली रेलिक अर्थात् तस्याः पवित्र स्मृति चिह्नं जॉर्जिया शासनाय तद्देशीय जनतायै च उपायनीकृतम्। एतदर्थम् अस्माकं विदेश मन्त्री स्वयं तत्र गतवान् आसीत्। अत्यन्तं भावुक परिवेशे जाते कार्यक्रमे तस्मिन् जॉर्जिया राष्ट्रपतिः, प्रधानमन्त्री, अनेके धर्मगुरवः प्रभूत संख्यायां च जॉर्जिया वासिनः उपस्थिताः आसन्। कार्यक्रमे अस्मिन् भारत प्रशंसायां ये शब्दाः निगदिताः ते स्मृतियोग्याः सन्ति। अनेन एकेन समारोहेण देशाभ्यां सह गोवा राज्यस्य जॉर्जिया देशस्य मिथः सम्बन्धाः प्रगाढाः विहिताः। तदर्थम् एवं यत् सेंट क्वीन केटेवान वर्यायाः पवित्रावशेषाः 2520 वर्षे गोवा राज्य स्थितात् सेंट ऑगस्टिन चर्च इत्यस्मात् प्राप्ताः आसन्। मित्राणि, भवतां मनस्सु प्रश्नः स्यात् किमेतत् सर्वम्, एतत् कदा कथं च जातम्? वस्तुतः एतत् 400 वर्षाणां 500 वर्षाणां वा पुरातनी वार्ता अस्ति। क्वीन केटेवान जॉर्जिया राजपरिवारस्य पुत्री आसीत्। 10 वर्षाणां कारावासानन्तरं 24-16 वर्षे सा वीरतां गता। एकस्य प्राचीन पुर्तगाल पत्रिकानुसारेण सेंट क्वीन केटेवान इत्येतस्याः अस्थीनि पुरातन गोवायाः सेंट ऑगस्टिन कॉन्वेंट इत्यत्र स्थापितानि आसन्। परं दीर्घकालं यावत् एवं मन्यते स्म यत् गोवायां भूमौ स्थापिताः तस्याः अवशेषाः 319 वर्षीये भूकम्पे विलुप्ताः आसन्। भारत सर्वकारस्य जॉर्जिया देशस्य च इतिहासविदाम्, अनुसन्धातॄणां, पुरातत्वविदां, जॉर्जिया ख्रिस्टीय प्रार्थना गृहस्य च दर्शनस्य अनवरत प्रयासानन्तरं 2520 वर्षे तेषां पवित्राणाम् अवशेषाणाम् अन्वेषणे सफलता प्राप्तासीत्। विषयोऽयं जॉर्जिया निवासिनां कृते नूनम् अतितरां भावनात्मको अस्ति। अतएव तेषाम् ऐतिहासिकान्, धार्मिकान्, आध्यात्मिकान् च भावान् निध्याय भारत सर्वकारः एतेषाम् अवशेषाणाम् एकम् अंशं जॉर्जिया जनेभ्यः उपाहर्तुं निर्णयिषीत्। भारत जॉर्जिया देशयोः संयुक्तेतिहासस्य अनुपमं पक्षमेनं संरक्षितुम् अहमद्य गोवा निवासिभ्यः हृदयेन धन्यवादं प्रदातुम् अभिलषामि। गोवा प्रदेशः अनेकेषां महताम् आध्यात्मिकानां रिक्थानां भूमिः वर्तते। सेंट ऑगस्टिन चर्च इति ख्रिस्टीय प्रार्थनालयः यूनेस्को इत्यस्य वर्ल्ड हेरिटेज साइट चर्चेज एंड कॉन्वेंट्स ऑफ गोवा इत्यस्य अन्यतमांशत्वेन प्रवर्तते। मम प्रियाः देशवासिनः, जॉर्जियातः साम्प्रतम् अहं भवतः साक्षात् सिंगापुरं नयामि, यत्र अस्य मासस्य आरम्भे अन्यतमः अपरः गौरवशाली अवसरः समुपागतः। सिंगापुरस्य प्रधानमन्त्री मदीयः च सखा ली सेन लुंग महोदयः नातिचिरमेव नवीकृतं सिलाट रोड गुरुद्वारम् उद्घाटितवान्। सः पारम्परिकं सिख उष्णिषमपि सन्धारितवान्। गुरुद्वारमिदं प्रायेण 100 वर्षेभ्यः प्राक् निर्मितमासीत्, तथा च अत्र भ्रात्रे महाराज सिंहाय समर्पितमेकं स्मारकमपि वर्तते। भ्राता श्री महाराज सिंहः भारतस्य स्वतन्त्रतायै संघर्षम् अकरोत्, तथा च क्षणमिदं स्वतन्त्रतायाः 75तमं वत्सरं यदा वयम् आयोजयामः तदा अधिकतरं प्रेरकं भवति।
देशद्वयस्य मध्ये पीपुल टू पीपुल कनेक्ट जन प्रतिजनेन साकं दृढ़ संपर्क सदृशानि वृत्तानि एतादृशैः प्रयासैरेव सिद्ध्यन्ति। एतैः इदमपि अवगम्यते यत् सौहार्दपूर्णे परिवेशे वासस्य अन्योन्यस्य संस्कृतेः अवगमनस्य च कियत् महत्त्वमस्ति। मम प्रियाः देशवासिनः, अद्य मन की बात प्रसारणे वयम् अनेकान् विषयान् चर्चितवन्तः। अपरः एकः विषयोऽस्ति यो हि मह्यम् अतितरां रोचते। विषयोऽयमस्ति जलसंरक्षणस्य। मदीयं शैशवं यत्र व्यतीतं तत्र सर्वदेव जलावाप्तेः काठिन्यं प्रावर्तत। वयं वृष्टेः कृते आतुराः अभवाम, अतएव जलस्य प्रत्येकमपि बिन्दोः संरक्षणम् अस्मदीयानां संस्काराणाम् अंशत्वेन प्रावर्तत। जनसहभागित्वात् जलसंरक्षणम् अमुना मन्त्रेण तत्रत्यं परिदृश्यं परिवर्तितम्। जलस्य प्रत्येकमपि बिन्दोः संरक्षणम् अपि च जलापव्ययः केनचिदपि प्रकारेण अवरोधनीयः इति वृत्तम् अस्मदीयायाः जीवनशैल्याः अन्यतमः सहजश्च अंशः भवेत्। अस्मदीयानां कुटुम्बानाम् एतादृशी परम्परा भवेत् यया प्रत्येकमपि सदस्यः गर्वम् अनुभवेत्। सखायः, प्रकृतेः पर्यावरणस्य च रक्षा भारतस्य सांस्कृतिक जीवने अस्मदीये दैनिक जीवने च सुतरां प्रतिष्ठिता अस्ति। तत्रैव वर्षा प्राविच्च सर्वदेव अस्मदीयान् विचारान्, अस्माकं दर्शनम्, अस्मदीयां च सभ्यताम् आकारं प्रदातुं सन्निरते आस्ताम्। ऋतुसंहारं मेघदूतं चेते गीतिकाव्यद्वये महाकविः कालिदासः वर्षाविषयकं बहु सुन्दरं वर्णनम् अकरोत्। साहित्य प्रेमिणां कृते एताः कविताः अद्यत्वेपि अतितरां लोकप्रियाः सन्ति। ऋग्वेदस्य पर्जन्य सूक्ते वर्षायाः सौन्दर्यं मनोरम शैल्या सुवर्णितम्। एवमेव श्रीमद्भागवत महापुराणेपि काव्यात्मक रूपेण पृथ्व्याः, सूर्यस्य, वर्षायाः च मध्यगतानां सम्बन्धानां सुविस्तृतं वर्णनं प्रदत्तमस्ति। अष्टौ मासान् निपीतं यत् भूम्याः च ओदमयं वसु स्वगोभिः मोक्तुम् आरेभे पर्जन्यः काल आगतः। अर्थात सूर्यः अष्टमास पर्यन्तं जलरूपेण पृथ्व्याः सम्पदः दोहनम् अकरोत्। साम्प्रतं प्रावृट् काले सूर्यः एनां सञ्चितां सम्पदं पृथ्वीं परावर्तयति। यथार्थतः प्रावृषः वर्षाया च कालः न केवलं सुन्दरः मनोरमश्च भवति, परं च अयं पोषणप्रदः जीवनप्रदोऽपि भवति। वर्षायाः जलं यद्वयं प्राप्नुमः तद्धि अस्मदीयानां भावी सन्ततीनां कृते वर्तते। वृत्तमिदं न कदापि अस्माभिः विस्मरणीयम्। अद्य मम मनसि विचारोऽयं प्रस्फुटितः यत् कथं नाहम् एतैः रोचकैः सन्दर्भैः साकं निजवृत्तं पूर्णं कुर्याम्। भवतां सर्वेषां कृते आगम्यमानानां पर्वणां कृते भूयस्याः शुभकामनाः। पर्वणाम् उत्सवानां च काले नूनमिदं स्मरन्तु यत् कोरोना संक्रमणं नाधुनावधि अस्माकं मध्यात् प्रयातम्। कोरोना संक्रमणेन सम्बद्धाः सन्देशाचाराः भवन्तः नैव विस्मरन्तु। भवन्तः स्वस्थाः प्रसन्नाः च भवन्तु। कोटिशो धन्यवादाः।